श्रीगणेशाय नमः अथ षडङ्गन्यास हरिः ॐ मनोजति॒र्जुहता माजस्य बृहस्वतिर्जज्ञ मीमन् तनो त्वरिष्ठं यज्ञु विश्वेदेवास इह मादयन्तामो प्रतिष्ठ ॐ हृदयाय नमः हरिः ॐ अबोधग्निः समिधा जनानां प्रतिधेनु मी ज्वा इव प्रभयामुज्झिहानाः प्रवानवः सिसतेनाकमक्ष ॐ शिरसि स्वाहा हरिः ॐ मूर्धानिवो अरतिं पृथिव्या वैश्वानर प्रेत आजातमग्निम् कविगु सम्राजमतिथिन् जनानामा सन्नापात्रन् देवाः ॐ शिखैव सट ॐ र्मणादयामि सोमस्त्वा राजामृतेनानुभस्ताम् उरोर्वरीयो वरुणस्ते कृणो तु जयन्तं त्वानुदेवा मदन्तु ॐ कवचाय हुं आरिहि ओम मा विश्वा तस् तक्षुरोता विश्वातो मूको विश्वातो बाहुरुता विश्वा तस्पा त संबाहु ब्यंदामती संपा तत्र धवा पृथु भूमि जानय देव एकः ओम नेत्रत्रयय वौषट अरिहि ॐ म मानस्तोके मान आयुकि मानो गोखु मानो अश्व खुरीरिकः मानो वीरानुद्रवामि नो सदा मिद्वाहा ॐ अस्त्राय फट् ध्यायि नित्यं महे सं चारुचन्द्रावतं सं रत्नाकल्पोज्ज्वलाङ्गं परशुमृगवरा भीतिहस्तं प्रसन्नं पद्मासीनं समन्तात्स्तु तममरगणैर्व्याघ्रप्रतिम्बसानम् विश्वाद विश्वबीज निखिल पंचवक्म त्रिनेत्र नम पार्वती पतय हर हर महादेव